जय श्री कुल देवता। गुप्त नवरात्रि के पंचम दिन माँ स्कंद माता की आराधना से अद्भुत शक्ति और दिव्य संरक्षण प्राप्त होता है। स्कंद माता स्तोत्र के पाठ से घर परिवार पर आई बाधाएं, रोग संकट और शत्रुजनित पीड़ाएं नष्ट हो जाती हैं और माँ की कृपा से जीवन में सुख समृद्धि और निर्भयता का वास होता है। तो आइए आज पंचम गुप्त नवरात्रि पर सुने इस दिव्य पाठ को। श्री स्कंद माता स्तोत्रम। नमः स्कंद मातां देवीं मोक्षदां सुखदायिनीं रक्षां देहि महादेवी सर्वपाप विनाशिनीं वन्दे त्वां सर्वपापग्निं सर्वकामफलप्रदां स्कन्दमातां नमस्यामि दुःखदाह विनाशिनीं दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे नमस्ते सर्वलोकानां रक्षां कुरु सनातनी स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं देवी त्वं शरणं यामि सर्वकामफलप्रदे मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु एहि सर्वदुःखेषु मम रक्षां सदा कुरु सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम् इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः। नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं रक्षां देहि महादेवी सर्वपापविनाशिनीं वन्दे त्वां सर्वपापग्निं सर्वकामफलप्रदां स्कन्दमातां नमस्यामि दुःखदाह विनाशिनीं दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे नमस्ते सर्वलोकानां रक्षां कुरु सनातनी स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं देवी त्वं शरणं यामि सर्वकामफलप्रदे मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु एहि सर्वदुःखेषु मम रक्षां सदा कुरु सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम् इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः। नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं रक्षां देहि महादेवी सर्वपापविनाशिनीं वन्दे त्वां सर्वपापग्निं सर्वकामफलप्रदां स्कन्दमातां नमस्यामि दुःखदाह विनाशिनीं
दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे नमस्ते सर्वलोकानां रक्षां कुरु सनातनी स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं देवी त्वं शरणं यामि सर्वकामफलप्रदे मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु एहि सर्वदुःखेषु मम रक्षां सदा कुरु सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम् इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं रक्षां देहि महादेवी सर्वपापविनाशिनीं वन्दे त्वां सर्वपापग्निं सर्वकामफलप्रदां स्कन्दमातां नमस्यामि दुःखदाहविनाशिनीं दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे नमस्ते सर्वलोकानां रक्षां कुरु सनातनी स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं देवी त्वं शरणं यामि सर्वकामफलप्रदे मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु एहि सर्वदुःखेषु मम रक्षां सदा कुरु सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम् इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं रक्षां देहि महादेवी सर्वपापविनाशिनीं वन्दे त्वां सर्वपापग्निं सर्वकामफलप्रदां स्कन्दमातां नमस्यामि दुःखदाहविनाशिनीं दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे नमस्ते सर्वलोकानां रक्षां कुरु सनातनी स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं देवी त्वं शरणं यामि सर्वकामफलप्रदे मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु एहि सर्वदुःखेषु
मम रक्षां सदा कुरु सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम् इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं रक्षां देहि महादेवी सर्वपापविनाशिनीं वन्दे त्वां सर्वपापग्निं सर्वकामफलप्रदां स्कन्दमातां नमस्यामि दुःखदाहविनाशिनीं दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे नमस्ते सर्वलोकानां रक्षां कुरु सनातनी स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं देवी त्वं शरणं यामि सर्वकामफलप्रदे मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु एहि सर्वदुःखेषु मम रक्षां सदा कुरु सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम् इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं रक्षां देहि महादेवी सर्वपापविनाशिनीं वन्दे त्वां सर्वपापग्निं सर्वकामफलप्रदां स्कन्दमातां नमस्यामि दुःखदाहविनाशिनीं दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे नमस्ते सर्वलोकानां रक्षां कुरु सनातनी स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं देवी त्वं शरणं यामि सर्वकामफलप्रदे मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु एहि सर्वदुःखेषु मम रक्षां सदा कुरु सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम् इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं रक्षां देहि महादेवी सर्वपापविनाशिनीं वन्दे त्वां सर्वपापग्निं सर्वकामफलप्रदां स्कन्दमातां नमस्यामि दुःखदाहविनाशिनीं दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे नमस्ते सर्वलोकानां रक्षां कुरु सनातनी स्कन्दमातां शरणं यामि
भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु। विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः। स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं। देवी त्वं शरणं यामि सर्वकामफलप्रदे। मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी। रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा। स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु। एहि सर्वदुःखेषु मम रक्षां सदा कुरु। सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम्। इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः। सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः। नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं। रक्षां देहि महादेवी सर्वपापविनाशिनीं। वन्दे त्वां सर्वपापघ्नीं सर्वकामफलप्रदां। स्कन्दमातां नमस्यामि दुःखदाहविनाशिनीं। दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे। नमस्ते सर्वलोकानां रक्षां कुरु सनातनी। स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु। विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः। स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं। देवी त्वं शरणं यामि सर्वकामफलप्रदे। मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी। रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा। स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु। एहि सर्वदुःखेषु मम रक्षां सदा कुरु। सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम्। इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः। सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः। नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं। रक्षां देहि महादेवी सर्वपापविनाशिनीं। वन्दे त्वां सर्वपापघ्नीं सर्वकामफलप्रदां। स्कन्दमातां नमस्यामि दुःखदाहविनाशिनीं। दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे। नमस्ते सर्वलोकानां रक्षां कुरु सनातनी। स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु। विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः। स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं। देवी त्वं शरणं यामि सर्वकामफलप्रदे। मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी। रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा। स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु। एहि सर्वदुःखेषु मम रक्षां सदा कुरु। सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम्। इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः।
सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः। नमः स्कन्दमातां देवीं मोक्षदां सुखदायिनीं रक्षां देहि महादेवी सर्वपापविनाशिनीं वन्दे त्वां सर्वपापघ्नीं सर्वकामफलप्रदां स्कन्दमातां नमस्यामि दुःखदाहविनाशिनीं दुर्गे दुर्गतिनाशिन्ये सर्वलोकसुखप्रदे नमस्ते सर्वलोकानां रक्षां कुरु सनातनी स्कन्दमातां शरणं यामि भक्तानां भयहारिणीं पुत्रपौत्रप्रदात्रीं च मम रक्षां सदा कुरु विद्यां देहि महादेवी ज्ञानं च देहि नित्यशः स्कन्दमातां प्रणमामि सर्वदुःखविनाशिनीं देवी त्वं शरणं यामि सर्वकामफलप्रदे मम रक्षां सदा कुर्यात् सर्वतो भयनाशिनी रोगान्नाशय देवी त्वं दारिद्र्यं च भयं तथा स्कन्दमातां कृपां कुरु मम रक्षां सदा कुरु एहि सर्वदुःखेषु मम रक्षां सदा कुरु सर्वं पापं हरन्तु त्वं मोक्षार्थं देहि दर्शनम् इदं स्तोत्रं पठेद् विद्वान् स्कन्दमाता प्रसादतः सर्वान् कामान् वाप्नोति स च रक्षां लभेन्नरः। श्रीस्कन्दमाता स्तोत्रम् श्रीस्कन्दमाता दिव्यार्पणमस्तु।